मुमुच्चु पंचकं विहायैनः कृत्वा क्रतुविदुरकर्मादिविहितं धियं संशोध्यात्वा चिजयदवलोकादिनिकरं समाराध्याचार्यं नतिविमति शुश्रूणमुखैः प्रपन्नः सन्पृच्छेद्विदिशितमात्मीयमखिलं विचार्यात्मानं स्वं श्रुतिगदितसच्चित्सुखमयं परब्रह्मासीति श्रवणमननध्यानकरणैः अहं ब्रह्मास्मीति दृढमवगतिं गम्य परमान् विवाद्येदं दृश्यं सकलमलमज्ञानसहितं विदित्वेतं तत्त्वं निखिलनिगमान्तैर्निगदितं निहत्वानर्थं वै सकलमपि जीवातु सहितं परानन्दो भूत्वा भवति भुवि भव्यो भूपति भो विधेयं कर्तव्यं विविधमपि हेयं ह्यधिगतं मुदो जीवन्मुक्तेर्यदि ह्यदि मनीषा स्वविदुषः तदा वृत्तिं वृत्तेरनिशमभिकुर्वन् बहुतितं विनाश्यैवं स्थौल्यं मलिनतरसत्त्वस्य मनसः सुसत्त्वा विभर्वात् परमसुखसिन्धौ हि विरमेत् सुभूमिं प्राप्ये मां परमसुखदां पञ्चममुखां सुखं भुक्त्वा बाह्यं दृढतरनिजारब्धमापि च विलाप्येदं विश्वं जगदगमयं हेतुसहितं चिदानन्दे शुद्धे भजति च विदेहामृतमयम् इति मुमुच्चु पञ्चकं सम्पूर्णम्।